अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्य श्रीरामपूज्यते।
प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते अपराजित नमस्तेऽस्तु नमस्तस्य श्रीराम पूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते
अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते। प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीराम पूज्यते।
प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु, नमस्तस्य श्रीराम पूज्यते। प्रस्थान करिष्यामि, कार्यसिद्धि भवन्तु अस्ते।
अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते। अपराजित नमस्ते अस्तु। नमस्तस्यै श्रीरामपूज्यते प्रस्थान करिष्यामि कार्यसिद्धि भवन्तु अस्ते।